ତ ହାଏ ଫ୍ରେଣ୍ଡସ୍, ନମସ୍କାର। ଆମର ଆଉ ଗୋଟେ ବ୍ଲଗ୍କୁ ଆପଣମାନେ ସ୍ୱାଗତ। ଆପଣମାନେ କେମିତି ଅଛନ୍ତି? ମୁଁ ତ ଭଲ ଅଛି, ଆଶା କରୁଛି ଆପଣମାନେ ବି ଭଲ ଥିବେ। ଆମର ଆଜି ନା ଘରେ ହନୁମାନ ମେଳା ହେଉଥିଲେ। ତ ଆମର ଆଜି ଘରେ କେମିତି ସବୁ ହନୁମାନ ମେଳା ହେଲା, ସବୁ ଭିଡ଼ିଓ ଦେଖିବି। ସବୁ ଭିଡ଼ିଓ କଣ୍ଟିନ୍ୟୁ କରନ୍ତୁ ଆଉ ଚାଲନ୍ତୁ ଦେଖିବା ହନୁମାନ ମେଳା କେମିତି ହେଉଛି। अवबुन्धनं दैवीयं स्वाहा। ॐ गङ्गुमावाहयामि, गङ्गे च जमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् भवः तत्र या गङ्गा प्रभास पुष्करिणी च एतानि पुण्यतीर्थानि सङ्कल्पकाले भवन्ति। ॐ श्री विष्णु हर विष्णु हर विष्णु, शुक्लाम्बरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नोपशान्तये स्तुते सकलकल्याणं भाजनं यत्र यत्र पुरुषो तमज नित्यं प्रजां भूमादिग्रहयोगलग्नपुरं मुक्तां सत्यसेवं विशिष्टायं शुभपुण्यतिथौ नागस्य गोत्राय अजय कुमार वीरब्रह्माणां सर्वपाप सर्वदुःख सर्वक्लेश हरोहरं सपरिवाराय। तन्नो हनु प्रचोदयात्। नमो नमः, नमस्करोमि। नमो नमो रामाय रमत्रं हनुमत रुद्रात्मकाय हुं फलस्वामिनः हनुमते आसनं समर्पयामि। हुं हनुमत रुद्रात्मकाय हुं फल स्वाहा। वीर हनुमते पादासनं समर्पयामि। हुं हनुमत रुद्रात्मकाय हुं फलस्वामिनः हनुमते पाद्यं अर्घ्यं स्वाहा। अर्घ्यपतिः आचमनीयं समर्पयामि। हुं हनुमत रुद्रात्मकाय हुं फलस्वामिनः हनुमते पञ्चामृतेनहं स्नानं समर्पयामि। ॐ हुं हनुमत रुद्रात्मकाय हुं फलस्वामिनः हनुमते शुद्ध उदकनं स्नानं समर्पयामि। गन्धर्व नमः। ॐ गन्धद्वारा दुष्टा नित्यपुष्टिकरिशनीश्वरी सर्वभूतानि त्वामिह पयिह श्रियं वीर हनुमते गन्धपुष्पकं समर्पयामि। ହଁ, କହୁଛି ରହ, କହୁଛି, ଦଉ ତୋତେ ଏଇନା। ଯୋଉଟା ପକଉଛୁ। महामुद्रा परमीकरणी पूज्यात। ॐ भूर्भुवस्सुः रामचन्द्राय सपरिवाराय वीर हनुमते संगापंगाय सायुधाय सपरिवाराय कुरु नैवेद्यं स्वाहा। नैवेद्यपत्याचमनीयं समर्पयामि। प्राणोपानदानाय समानाय स्वाहा। मुखवासकमुतोऽहं ताम्बूलं समर्पयामि। मुखवासकं तः ताम्बूलं समर्पयामि। ताम्बूलपतिः आचमनीयं समर्पयामि। भोर भई दिन चढ़ गया मेरी अम्बे, भोर भई दिन चढ़ गया मेरी अम्बे, हो रही जय जयकार मंदिर विच आरती जय मां, हे दरबारा वाली आरती जय मां। ଆଉ ଗୋଟେ ଲାଇନ୍ ମାରିବ। ପବନ ଦଉଛି, ବାଗେଇ ଯିବେ ସେପଟକୁ। ହ୍ୟାଲୋ, କହୁନ, କ'ଣ କଲି? କ'ଣ ହେଇଛି, କ'ଣ ହେଇଛି, କ'ଣ ହେଇଛି? ତୁମର କୁକୁର କାଟିବ ନା ସେ। गौरी प्रचोदयात्। सं जय दुर्गाय, ॐ जय दुर्गाय स्वाहा, ॐ जय दुर्गाय। ॐ आकृष्टेन्द्र दशाप्रमाणं स्वयं सवितारथन देवजातु भुवनानि वसं शम्भुनि सूर्यनारायणाय दिवाकराय विद्महे प्रभाकराय धीमहि तन्नो सूर्य प्रचोदयात्। सूर्यनारायण। ଦେଖ, ଝିଅ କେମିତି କରିଛି, ପୁରା ସଜାଡ଼ିଛି। ନନା ସଜାଡ଼ିଛନ୍ତି। ପୁରା ସଫା କରି ରଖିଛି। ନନା ତାଙ୍କର ସଜାଡ଼ିଛନ୍ତି। ଚାଉଳ ଲଗେଇ। ସଫା କଲେ। ମାମୁଁକୁ ଡାକିଦେବା। କିଛି କହୁନି, କିଛି ଗୀତ। ହଁ, ମାମୁଁ କୁଆଡ଼େ ଗଲେ? ହଁ, ହବ, ଆସେ। ହଁ, ଲଗେଇଦା। ତାପରେ ମନ। ଷ୍ଟପେଜ୍।